गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु गुरुब्रह्मा गुरुर्विष्णुर्गुरुदेवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ओं। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये वागीसाद्यास्सु मनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। शारदा शारदाम्बोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात्। पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। गोष्पदीकृतवारासिं असकीकृतराक्षसं रामायण महामाला रत्नं वन्दे नीलात्मजम्। अञ्जनानन्दनं वीरं जानकी शोकनाशनं कपीशम् अक्षहन्तारं वन्दे लङ्काभयङ्करम्। आमिषीकृतमार्ताण्डं गोष्पदीकृतसागरं तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। श्रीराघवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वयरत्नदीपम् आजानुबाहुम् अरविन्ददलायदाक्षं रामं निशाचरविनाशकरं नमामि। वैदेहीसहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं वरदादिभिः परिवृतं रामं भजे श्यामलं। वामे भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वतलयोः वायुव्याधिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान् मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामलं। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनं च प्रणमामि पुनः पुनः। श्री सीतारामाभ्यां नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। हतान् मन्त्रिसुतान् बुद्ध्वा वानरेण महात्मना रावणः संवृताकारः चकारमतिमुत्तमां सविरूपाक्षयूपाक्षौ दुर्धरं चैव राक्षसं प्रघसंभासकर्णं च पञ्चसेनाग्रनायकान् सन्दिदेशदशग्रीवो वीरान्नयविशारदान् हनुमद्ग्रहणे व्यग्रान् वायुवेगसमान् युधि यातसेनाग्रगाः सर्वे महाबलपरिग्रहाः सवाजिरथमातङ्गाः सकपिः सास्यतामिति यत्तैश्च खलु भाव्यं स्यात् तमासाद्यवनालयं कर्म चापि समाधेयं देशकालाविरोधिनं न ह्यहं तं कपिं मन्ये कर्मणा प्रतितर्कयन् सर्वथा तन्महद्भूतं महाबलपरिग्रहं वानरोऽयमिति ज्ञात्वा न हि शुध्यति मे मनः नैवाहं तं कपिं मन्ये इथेयं प्रस्तुता कथा भवेदिन्द्रेण वा सृष्टम् अस्मदर्धं तपोबलात् सनाग यक्षगन्धर्वा देवासुरमहर्षयः युष्माभिः सहितैः सर्वैः मया सह विनिर्जिताः तैरवश्यं विधातव्यं व्यलीकं कञ्चिदेवनः यातसेनाग्रगाः सर्वे महाबलपरिग्रहाः सवाजिरथमातङ्गाः सकपिः सास्यतामिति तदेव नात्र सन्देहः प्रसह्य परिगृह्यताम् नावमान्यो भविद्भिश्च हरिर्धीरपराक्रमः दृष्टा हि हरयः पूर्वं मया विपुलविक्रमाः वाली च सह सुग्रीवो जाम्बवांश्च महाबलः नीलसेनापतिश्चैव ये चान्ये द्विविधादयः नैवं चेषां गतिर्भीमा न तेजो न पराक्रमः न मतिर्न बलोत्साहः न रूपपरिकल्पनं महत्सत्त्वमिदं ज्ञेयं कपिरूपं व्यवस्थितं प्रयत्नं महदास्थाय क्रियतामस्य निग्रहः कामं लोकास्त्रयस्येन्द्राः ससुरासुरमानवाः भवतामग्रतः स्थातुं न पर्याप्ता रणाजिरे
तथापि तु न यज्ञेन जयमाकाङ्क्षतारणे आत्मारक्ष्य प्रयत्नेन युद्ध सिद्धिर्हि चञ्चला ते स्वामि वचनं सर्वे प्रतिगृह्य महौजसः समुत्पेतुर्महावेगा हुतास समतेजसः रथैर्मत्रैश्च मातङ्गैः वाजिभिश्च महाजवैः शस्त्रैश्च विविधैस्तीक्ष्णैः सर्वैश्चोपचिताबलैः ततस्तु ददृशुर्वीरा दीप्यमानं महाकपिं रश्मिमन्तमिवोद्यन्तं स्वतेजोरश्मिमालिनं तोरणस्थं महोत्साहं महासत्वं महाबलं महामतिं महावेगं महाकायं महाभुजं तं समीक्षैव ते सर्वे दिक्षु सर्वास्वस्थिताः तैस्तैः प्रहरणैर्भीमैः अभिपेतु ततस्ततः तस्य पञ्चायसास्तीक्ष्णासिता पीतमुखासराः शिरस्युत्पल पत्राभा दुर्धरेण निपातिताः सतैः पञ्चभिराविद्धः शरैः शिरसि वानरः उत्पपातात् सदन्व्योम्नि दिशो दश निनादयन् ततस्तु दुर्धरो वीरः शरधः सद्य कार्मुकः किरन्न सरसतैस्तीक्ष्णैः अभिपेदे महाबलः सकिपिर्वारयामास तं व्योम्नि सरवर्षिणं वृष्टिमन्तं पयोधान्ते पयोदमिव मारुतः अर्ध्यमानस्ततस्तेन दुर्धरेण नीलात्मजः चकार कथनं भूयो व्यवर्धत च वेगवान् सदूरं सहसोत्पत्य दुर्धरस्य रथे हरिः निपपात महावेगो विद्युद्राशिर्गिराविव ततः स मथिताष्टास्वं रथं भग्नाक्षकूबरन् विहायस्य पतद्भूमौ दुर्धरस्त्यक्तजीवितः त्वं विरूपाक्षयूपाक्षौ दृष्ट्वा निपतितं भुवि सञ्जातरोषौ दुर्धर्षौ उत्पेततु ररिन्दमौ सताभ्यां सहसोत्पत्य विष्ठितो विमलेम्बरे मुद्गराभ्यां महाबाहुः वक्षस्यभिहतः कपिः तयोर्वेगवतोर्वेगं विनिहत्य महाबलः निपपात पुनर्भूमौ सुपर्णसमविक्रमः ससालवृक्षमासाद्य समुत्पाट्य च वानरः तावुभौ राक्षसौ वीरौ जघान पवनात्मजः ततस्तां स्त्रीन् हतान् ज्ञात्वा वानरेण तरस्विना अभिपेदे महावेगः सहस्य प्रघसो हरिं वासकर्णश्च संक्रुद्धः शूलमादाय वीर्यवान् एकतः कपिशार्दूलं मनस्विनमवस्थितं पट्टिसेन सिताग्रेण प्रघसः प्रत्ययोधयत् भासकर्णश्च शूलेन राक्षसः कपिसत्तमम् शताभ्यां विक्षतैर्गात्रैः असृग्धित तनूरुहः अभवद्वानरः क्रुद्धो बालसूर्यसमप्रभः समुत्पाट्य गिरेशृङ्गं समृगव्यालपादपं जघान हनुमान् वीरो राक्षसौ कपिकुञ्जरः गिरिशृङ्ग सुनिष्पिष्ट्यौ तिलसस्तौ बभूवतुः ततस्तेष्व वसन्नेषु सेनापतिषु पञ्चसु बलं तदवशेषं च नाशयामास वानरः अश्वैरस्वान् गजैर्नागान् योधैर्योधान् रथैरथान् सकपिर्नाशयामास सहस्राक्ष इवासुरान् हतैर्नागैश्च तुरगैः भग्नाक्षैश्च महारथैः हतैश्च राक्षसैर्भूमि रुद्धमार्गासमन्ततः ततः कपिस्तान् ध्वजिनीपतीन्द्रने निहत्य वीरान् सबलान् सवाहनान् तदेव वीरः परिगृह्य तोरणं पृथक्षणः काल इव प्रजाक्षये। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 46 सर्गः। एतत्फलं रामचन्द्रार्पणमस्तु। मंगलं कौसलेन्द्राय महनीयगुणात्मने चक्रवर्तितनूजाय सार्वभौमाय मंगलम्। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी। देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः।
అపుత్రా పుత్రిణః సంతు పౌత్రిణః అధనాः సదనాः సంతు జీవంతు శరదాం శతం చరితం రఘునాథస్య శతకోటిప్రవిస్తరం ఏకైకమక్షరం ప్రోక్తం మహాపాతకనాశనం శృణ్వన్ రామాయణం భక్త్యా యః పాదం పదమేవ వా సయాతి బ్రహ్మణస్థానం బ్రహ్మణా పూజ్యతే సదా రామాయ రామభద్రాయ రామచంద్రాయ వేధసే రఘునాథాయ నాథాయ సీతాయాః పతయే నమః లాభస్తేషాం జయస్తేషాం కుతస్తేషాం పరాభవః ఏషామిందీవర్ష్యామో హృదయస్థో జనార్దనః మంగళం కోసలేంద్రాయ మహనీయ గుణాబ్దయే చక్రవర్తితనూజాయ సార్వభౌమాయ మంగళం అమృతోత్పాదనే దైత్యాన్ ఘ్నతో వజ్రధరస్య యత్ అదితిర్మంగళం ప్రాదాత్ తత్తే భవంతు మంగళం వేదాంతవేద్యాయ మేఘశ్యామలమూర్తయే పుంసాం మోహనరూపాయ పుణ్యశ్లోకాయ మంగళం విశ్వామిత్రాంతరంగాయ మిథిలానగనీపతే భాగ్య